महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजोवारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। तदेव उक्तं। शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो वैयासकी ऋषिं कविम् एतत् शुश्रूषतां विद्वन् सूतनोर्हसि भाषितुं कथा हरिगणोदर्काः सतां स्युः सदसि ध्रुवम्। स वै भागवतो राजा पाण्डवेयः महारथः बालः क्रीडनकैः क्रीडन् कृष्णक्रीडां याददे। एतदिदानीम् उच्यते। किमुच्यते? यदा अयं परीक्षित् राजा बालकः आसीत् तदानीं सः क्रीडनकैः क्रीडन् सः कृष्णक्रीडाम् एव सः आददे। अर्थात् कृष्णक्रीडायामेव तस्य मनः आसीत्, अन्यां क्रीडां नैव स्वीकृतवान् अयं राजा। अतः अयं राजा महान् वर्तते इति उच्यते। बालक्रीडनकैः क्रीडन् कृष्णक्रीडां याददे। क्रीडासाधनैः क्रीडाव्यापारैः कृष्णक्रीडां कृष्णपूजादिरूपां क्रीडां सह राजा स्वीकृतवान् आसीत्। वैयासकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदाराः सतां स्युः हि समागमे। अतः अस्तु उभयोस्सत्त्वम् एवञ्च श्रोता पुनः अत्यन्तं समीचीनः, वक्ता च अत्यन्तं समीचीनो वर्तते। एवञ्च उभयोः समीचीनताम् अत्र अनुभवामः। ततः किमभूत्? वैयासिकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदाराः सतां स्युः हि समागमे। उरुभिः उत्कृष्टैः, उरुभिः इत्यस्य उत्कृष्टैः ब्रह्मादिभिः गीयते कः? भगवान् वासुदेवः। अतः उरुगायः, उरुगायः कः भवति? उरुगाय इत्यस्य भगवान् श्री वासुदेवः इत्यर्थः। अतः गुरुभिः गायते गीयते इति उरुगायः। उरुभिः उत्कृष्टैः ब्रह्मादिभिः निरन्तरं भगवान् वासुदेवः गीयते, अतः सः उरुगायः। एवञ्च उरुगायस्य विष्णोः गुणोदाराः अनेन सत्सभायां हरिकथायाः नियतत्वम् उपपादितम्। एवञ्च या सभा भवति सा सभा यदि सत्सभा भवति तर्हि तस्यां सभायां अन्यथा सा सभा गुणो वैयासिकिश्च भगवान् वासुदेवपरायणाः उरुगाय
गुणोदाराः सतां स्युः हि समागमे सतां समागमे सता यदा सज्जनानां समागमः भवति तत्सभायां पुनः उरुगाय गुणोदाराः भवन्ति उरुगायस्य विष्णोः गुणोदाराः उत्कृष्टगुणानाम् उदाहरणं कीर्तनमेव तत्र भवति श्रीकृष्णस्य हरेः विष्णोः माहात्म्यवर्णनमेव तत्र भवति इति अत्र स्पष्टम् उक्तम् अनन्तरम् आयुर्हरति वै पुंसाम् उद्यन्नस्तञ्चयन्नसौ तस्य ऋते यः क्षणो नीतः उत्तमश्लोकवार्तया एतदुच्यते आयुर्हरति वै पुंसाम् तस्य आयुषः उत्तमश्लोकवार्तया ऋते यक्षणः सः नीतः एव वृथा इत्यर्थः इदानीम् उच्यते एवञ्च यदा भवति तदा भगवद्विहाय यदि वृथैव क्षीयमाणम् आयुः अधिकतया सफलं कुरु इदानीं तव आयुः क्षीयमाणं वर्तते अतः अधिकतया सफलं करणीयम् इत्याशयेन एतदुक्तम् आयुर्हरति इति श्लोकत्रयेण उच्यते अत्र अत्र तस्य इति तत्शब्देन सूर्यप्रकृतः परामृश्यते इति प्रतीतिवारणाय अत्र व्याचष्टे किं तस्य इति सूर्यस्य क्षणरूप एकदेश अभावेन अत्र ग्रहण असंभवात् अतः आयुर्हरति वै पुंसाम् उद्यन्नस्तञ्च यन्नसौ इति वर्तते यन्नसौ इति असौ इति शब्देन अत्र सूर्यः न ग्रहणीयः उदयं प्राप्नोति अस्तं प्राप्नोति कः इति चेत् सूर्यः तथा नार्थः अत्र पुंसाम् उद्यन् अस्तञ्च यन्नसौ इति अत्र आयुषः प्रकृतत्वात् अपेक्षित अध्याहारेण इदानीं मूलं एवं वक्तव्यं तस्य आयुषः उत्तमश्लोकवार्तया ऋते यक्षणः सः नीतः नीत एव व्यर्थतां गच्छति इत्यर्थः उत्तमश्लोकवार्तयापि यक्षणः नीयते सोऽपि नीत एव भवति नष्टस्य अपुनरावृत्तेः इत्यतः तस्य तात्पर्यम् उक्तं वृथा इति वृथात्वात् नीत एव इति अत्र उक्तम् नीत एव इति एव शब्दस्यापि प्रयोगः ततश्च श्लोकस्य कः अर्थः इदानीम् इति चेत् असौ सूर्यः उद्यन् उद्गच्छन् एवं अस्तम् अदर्शनं गच्छन् सन् तस्य आयुषः तस्य आयुषः यः क्षणः वर्तते अर्थात् तस्य पुरुषस्य आयुषः यः क्षणः क्षणो नाम कालविशेषः वर्तते यदि उत्तमश्लोकवार्तया ऋते विना भवति उत्तमश्लोकस्य उत्तमश्लोकः उत्तमकीर्तिमान् भवति साक्षात् विष्णुः तस्य वार्ता तत्कथा तत्कथया विना ऋते भवति यदि भवति सः नीत एव सः
वृथैव सः कालः व्यर्थः एव भवति। अर्थात् उत्तमश्लोकवार्तया एव कालस्य व्ययः भवेत्। अन्यथा यदि व्ययः क्रियते तर्हि नीत एव वृथैव गच्छति। अतः अतः सूर्यः प्रतिदिनम् उद्यन् आगच्छति, अस्तञ्च गच्छति। तन्मध्ये अस्माकं बहुकालः उपलभ्यते। एवञ्च तस्मिन् काले अस्माभिः यदि विष्णोः कीर्तनं न क्रियते चेत् तर्हि अस्माकम् आयुः व्यर्थं। तथैव सः कालोऽपि नीत एव, वृथा एव, व्यर्थ एव भवति इति अत्र तात्पर्यम्। तरवः किन्न जीवन्ति, वस्त्राः किं न श्वसन्त्युत, न खादन्ति न मेहयन्ति किं ग्रामपशवः अपरे, एतदुच्यते। अत्र उच्यते अस्माकम् आयुषः फलं किम् इति चेत् जीवनमेव आयुषः फलम्। एवञ्च भगवत्कथा भगवद्वार्ता यदि न क्रियते आयुः व्यर्थं भवति इति कुतो वा उच्यते? आयुषः फलं किं? जीवनं। प्रातरुत्थाय काफीपानम्, अनन्तरं खादनं, पुनः स्वापः, एवं यज्जीवनं क्रियते तदेव आयुषः फलम् इति वक्तुं न शक्यते। किम् इति चेत् तदुच्यते तरवः किन्न जीवन्ति, ननु तेषां तरवः किं न जीवन्ति, वृक्षाः सन्ति, वृक्षाः अपि जलं पिबन्ति, वायुं स्वीकुर्वन्ति, एवञ्च वृक्षाणामपि जीवनं वर्तते किल। अतः अस्माकं वृक्षस्य च कः भेदः भवति? आवयोः समत्वं स्यात्, वयमपि वृक्षसमानाः भवामः। अतः अस्माभिः जीवनं नाम विष्णोः कथा कथनीया, श्रवणीया, श्रोतव्या इति यदि उच्यते तर्हि प्रश्नः क्रियते, ननु तेषां श्वासः नास्ति, श्वासोच्छ्वासं न कुर्वन्ति तरवः, अतः तरुभ्यः अस्माकम् आधिक्यं वर्तते इति यदि उच्यते तर्हि वस्त्राः किं नश्यन्ति वर्तते। वस्त्राः इति उच्यते। वस्त्राः किं कुर्वन्ति? वायुं स्वीकुर्वन्ति, पुनः प्रति प्रयच्छन्ति पुनः। वस्त्राः इति वर्तते। वस्त्राः इत्यस्य किम् उच्यते? कर्णाटकभाषायाम् अहं जानामि। पंपिंग, पंप्स वर्तते किल। पंप किं क्रियते? एयर पंप। एयर पंप किं क्रियते? वायुं स्वीकुर्वन्ति, पुनः एवं क्रियते चेत् वायुः बहिरागच्छति। एवञ्च वायुः अन्तरागच्छति, पुनः बहिरागच्छति। एवञ्च श्वासोच्छ्वासं कः करोति? एयर पंप करोति। अतः श्वासोच्छ्वास करणमेव जीवनम् इति यदुच्यते तर्हि भस्राः वर्तन्ते, तेऽपि श्वसन्ति, न खादन्ति न मेहन्ति किं ग्रामपशवः अपरे, ननु तासाम् आहारादिकं नास्ति किल। एयर पंप्स यद् वर्तते तद् एयर पंप किं क्रियते? वायुं स्वीकरोति, वायुं बहिर्निष्कासयति। किम् आहारं खादति वा? फलं खादति वा? नैव खादति। वयं तु श्वासोच्छ्वासं कुर्मः,
फलादिकं खादामः भोजनं कुर्मः ततः पर्यटनं कुर्मः अतः भस्रेभ्यः सकाशात् अस्माकं वैशिष्ट्यं वर्तते इति यदि उच्यते तर्हि एतदुच्यते न खादन्ति न मेहन्ति किं ग्रामपशवः अपरे एवञ्चेत् न खादन्ति नाश्नन्ति इत्यर्थः मेहनं रेतो मूत्रादि विसर्जनं ग्राम्याः ग्राम्याः ग्रामे भवाः ग्राम्याः अपर इत्युक्त्या एतेपि नराकाराः पशवः पशवः वर्तन्ते ते किं कुर्वन्ति किं न खादन्ति न मेहन्ति पशवः खादनं न कुर्वन्ति वा मलमूत्रादि विसर्जनं न कुर्वन्ति वा कुर्वन्ति अपरे ग्रामपशवः एवं कुर्वन्ति एवञ्च तेभ्यः सकाशात् अस्माकं किं वैशिष्ट्यं यदि अस्माभिः श्वासोच्छ्वासः क्रियते अनन्तरं वयं खादामः पिबामः मलमूत्रादिकं विसर्जयामः इति यदि उच्यते तर्हि पशवः अपि तथैव कुर्वन्ति एवञ्च पशुभ्यः अस्माकं को व्यत्यासः भवति पशुतुल्यत्वं समागतम् शोविड्वराहोष्ट्रकरैः सतुल्यः पुरुषः पशुः न यत्कर्णपतोपेतो जातु नाम गदग्रजः अत एव उच्यते तदेव इदानीं स्पष्टम् उच्यते श्वा श्वा वर्तते शोविड् असारमेयः अनन्तरम् असारमेयः विट् वराहः विट् वराहः इत्युच्यते अमेद्यं खादति सूकरः अतः विट् वराहो नाम इत्यर्थः श्वा शुनकः एवम् अमेय सूकरः अनदि क्यामल् इति उच्यते उष्ट्रः ज्ञातः खरः खरः नाम रासवः तदपि ज्ञातः एवञ्च तैः अयं पशुः पुरुषः तुल्यः भवति पुरुषाकारः पशुः भवति कुतः इदानीम् अत्र एवम् उच्यते सिंहस्य आकारः अन्यः गजस्य आकारः अन्यः उष्ट्रस्य शुनकस्य आकारः अन्यः परन्तु सर्वे ते पशवः एवमेव अस्माभिरपि खाद्यते पीयते इतस्ततः पर्यटनं क्रियते मेहनं क्रियते एवं चेत् अस्माकम् आकारः पुरुषाणाम् आकारः शुनकस्य शुनकात् भिद्यते गजात् भिद्यते यतः शुनकः अपि पशुः गजोपि पशुः शुनकस्य गजस्य च व्यत्यासो वर्तते यथा तद्वदेव शुनकस्य अस्माकं पुनः व्यत्यासो वर्तते एवञ्च अयं पुरुषः अपि कश्चन पशुरेव कुतः पशुः यत् श्वा वर्तते शुनकः यद्यत् करोति तदेव यदि वयमपि कुर्मः तर्हि शुनकः कश्चन पशुः वयमपि केचन पशवः कुतः अस्माकं व्यवहारे व्यत्यासो नास्ति इति उच्यते अतः आहारनिद्रा भयमैथुनानि सामान्यमेतत् पशुभिर्नराणाम् इति एतदेव उक्तम् अतः आहारः
निद्रा भयं मैथुनम् इत्यादिकं सर्वं पुरुषस्य मनुष्याणां पुनः पशुतुल्यमेव वर्तते। आहार निद्रा भयमैथुनानि सामान्यमेतत् पशुभिर्नराणाम्। यदि अस्माभिः श्रीकृष्णस्य कीर्तनं न क्रियते, श्रीकृष्णस्य कथा नोच्यते, न श्रूयते चेत् वयमपि पशवः एव। यतः शुनकः कृष्णकथां न शृणोति, न कथयति। यथा शुनकः न कथयति, न श्रूयते, तद्वदेव वयमपि तथैव यदि कुर्मः तर्हि शुनकात् गजाद्वा अन्य प्राणिभ्यः अस्माकं किमपि वैशिष्ट्यं न सिद्ध्यति। अतः यदि पुरुषो भवति, मनुष्यो भवति यदि, तर्हि सः बुद्धिमान् भवति, सः भगवद्विचारं करोति। यदि भगवद्विचारं न करोति तर्हि पशुसमान एव इत्यत्र उच्यते। शोविट् वराहोष्ट्रकरैः सतुल्यः पुरुषः पशुः। पुरुषाख्यः पशुः शुनकस्य विड्वराहस्य उष्ट्रस्य करस्य च सः तैः तुल्यः समानः भवति। न यत् उपेतः जातु नाम गदाग्रजः। गदाग्रजः कः? श्रीकृष्णः। गदाग्रजः नाम श्रीकृष्णः। श्रीकृष्णस्य कदापि अस्माभिः नामस्मरणं यदि न क्रियते तर्हि कर्णपथोपेतः न भवति, न श्रूयते। यदि नामश्रवणं नाम न श्रूयते, न कथ्यते, न कीर्त्यते, न गीयते चेत् पशुसमानः एव भवति। तदेव उच्यते। बिलेबतोरुक्रमविक्रमान्ये न शृण्वतः कर्णपुटे नरस्य जिह्वा सति दार्दुरिकेव चूत न चेत्प्रगायत्युर्गायगाथां भारपरं पट्टकिरीटजुष्टम् अपि उत्तमाङ्गं ननमेन्मुकुन्दं शावूकरो नो कुरुतः सपर्यां हरेर्लसत्काञ्चनकङ्कणो वा। इदानीम् एतत् सर्वम् उच्यते। तस्य अंगानि च सर्वाण्यपि अंगानि पुरुषस्य व्यर्थानि भवन्ति इति इदानीम् उच्यते। यदि कश्चन पुरुषः श्रीकृष्णकथां न करोति, न श्रूयते, नाम संकीर्तनं न करोति, यदि श्रीकृष्णस्य नाम न श्रूयते चेत् तस्य पुरुषस्य सर्वाण्यपि अंगानि व्यर्थानि इति इदानीम् उच्यते। बिलेबत उरुक्रम विक्रमान्ये तदुच्यते। बिलेव परमात्मनः माहात्म्यं यदि न श्रूयते तर्हि बिलं बिलं बिले हरेः यदि भवति जिह्वा असति दार्दुरिकेव। दार्दुरिकः वर्तते अर्थात् भेकः वर्तते। भेकः सर्वदा रटति। भेकस्य जिह्वा यथा रटनं करोति तथा यदि कृष्णनाम न कीर्त्यते तर्हि भेकस्य जिह्वा इव अस्माकं जिह्वा अपि व्यर्थतां गच्छति इति उच्यते। आचार्य भेकः कः? मन्दुकः। मन्दुकः। धन्यवादः। फ्राग्। फ्राग्। मन्दुकः।
मण्डूकः बेकः बेकः मण्डूकः दर्दुरः इति उच्यते। न चेत् प्रगायत्युरुगाय गाताम् यदि उरुगायस्य गातां यदि न गायति तर्हि इयं जिह्वा असती दार्दुरिकेव भेकः तदीय जिह्वा इव अस्माकं जिह्वा अपि असती भवति इति उच्यते। हरे नमः। श्रीकृष्णार्पणमस्तु। हरे नमः।